श्रीनारायण सहस्रनाम स्तोत्रम्। श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुम्वापिका क्षेत्रे जातं योगेश्वरं प्रति वीतिहोत्रो महो योगे वने योगेश्वरो भवत् हिमाचले बदर्यां स तपस्तेपेति दारुणम् सर्वयोगकलः प्राप यथा शम्भुस्तथा भवत् तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत् ऊर्जा कृष्णाष्टमी जन्म महोत्सवश्च यः कृतः शारदा पूजनाद्यं च यन्नकोटमहोत्सवः एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ आययौ कुङ्कुमवापे क्षेत्रे कृष्णनारायणं सहस्ररूपधर्तासौ वीतिहोत्रः समाधिमान् मार्गशीर्षतृतीयायाम् अश्वपट्टसरस्तटे सेतुमाश्रित्य च न्यग्रोध अस्याधोधान्निजासनं सहस्ररूपधर्तासौ संकल्प्य निशसादः मम मूलस्वरूपं च अगत्याश्लिष्येत्रमापतिः ततः सहस्ररूपैश्च अश्लिष्येन्मां स प्रभुः पुनः ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे निवस्येत्र सदानुगः मोक्षं प्रसादयिष्येत्र बदर्यान् प्रयोजनं न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः यत्रात्मनो भवेत् पुष्टिर्येन तरति सागरं यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेज्जनः यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेज्जनः यस्माच्छिक्षामवाप्येत ऐश्वर्यं च मत्कृतिं तथा दिव्यभावमधितिष्ठेत्तं गुरुं त्वाश्रयेज्जनः गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा अलौकिकेन शिष्येण अलौकिका गुरवो धृताः मयाप्यलौकिकः सोऽयं कर्तव्यो भगवान् गुरुः यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते माता गुरुर्हि जनुदा पिता गुरुर्हि बीजदः अन्ये रक्षाकराः सन्ति देहस्य गुरवो हि ते भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि कलाकौशल्यशिक्षाया दातारो गुरवोऽपि च त एते देहयात्राया भवन्ति गुरवः खलु आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः निर्मूलां वासनां कृत्वा परमेशप्रदर्शकः आत्मना परमात्मानं प्रापको दिव्यमोक्षदः ब्रह्मलोकप्रेषकश्च गुरुः श्रेष्ठतमो हि सः गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम् अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः गमयत्यक्षरं धाम रमयत्यपि धामिना गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान् साधुशीलो गुरुश्चापि नारायणः परो गुरुः
भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः गुरोः साक्षात्कारयिता गुरुर्गुरुर्यतोऽत्र सः स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः गुरुः सर्वावताराणां सतीनां च सतां गुरुः ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्युवासिनां प्रजेशानां कर्मठानां भक्तानां च परो गुरुः गुरूणां यावतामग्र्यो नारायण गुरुर्गुरुः अनादि श्रीकृष्ण नारायणः श्रीकृष्णवल्लभः श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां मया लब्धः समे पूर्णं करिष्यत्येव मानसं निवस्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरं संचिन्तेति वीतिहोत्र ध्यानमग्नः सहस्रधा सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे स्नातारो गुहपरश्चर्यं कस्येमानि समानि वै रूपाणि के चागता वै योगिनोऽत्र सहस्रशः समवेशाः समदेहा समाङ्गाः सन्ति सदृशाः समकेशाः समध्यानाः समानपरिमाणकाः भ्रातरो वा भवन्त्येते धाम मुक्ता भवन्ति वा बदरीवासिनो वापि श्वेतमुक्ताः किमागताः शङ्करस्य गणाः किं वा देवास्तापसरूपिणः साध्या वा देवता यद्वा मेरुवासाहितापसाः क एते तु भवेयुर्वै चन्द्रास्या भास्करप्रभाः ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः न वदन्ति न पश्यन्ति न प्राणाञ्चालयन्त्यपि स्थिरमानाः स्थिरचिता ईश्वरः स्युश्च केन्विमे इत्येवं तर्कयन्तो वै कुम्कुम्वापिका जनाः सङ्घशो वै समायान्ते द्रष्टुं कुतूहलान्विताः केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते अस्य दर्शनलाभार्थं नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे अधुना ते दृश्यतां गताः रुद्राः सहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो द्रष्टुमायान्ति सद्वरं तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ते दिक्पालाः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्राः सहस्रशः वैमानिकाः समायान्ते लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ते यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुर्गान्धर्वा यक्षा वा धनदाश्च वा चारणाः पर्वतवासा मुनयो वा वनस्थिताः परं सादृश्यमेवैषा मपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतं ये वा के वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्दैव योगेन पुण्यवद्भिः सुभाग्यकैः अवश्यमेषां विज्ञानं क्षणेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः सङ्घश एवः प्रपश्यन्ति सरस्तीरे सहस्रयोगिनस्तदा अथ श्रीमद्बालकृष्णो नारायण गुरुर्गुरु समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दं जानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समुत्तोल्य समाहूय नाम्ना तं वीतिहोत्रक उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनं
समाश्लिष्यद्धसस्तूर्णम् स्वयं सहस्रधाभवत् समुत्थितैः सहस्रस्व रूपैराश्लिष्यदच्युतः ततस्तूर्णम् हरिश्चैका स्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावत् श्रीबालकृष्णोऽपि बभूव ऋषभो गुरुः वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठा परः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषो वीतिहोत्रोऽपि च गुरु मृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरम् त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्ण नारायणस्त्वं परमेश्वरः अवतारा हर्षभाद्यास्तवैव श्रीपते विभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणम् सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणम् भूमा त्वं पुरुषः संज्ञः पुरुषोत्तम इत्यपि ब्रह्म विष्णु महेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान् महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनु कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानाम् अन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चास्य त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रियस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मन्मथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ज्ञेयमेव त्वमेवासि परेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं शक्तिर्बलं त्वमेव च नीतिर्भक्तिवृषो रागो वैराग्यं च त्वमेवः त्वं प्राणस्त्वं जीवनं च नैकधा चैकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमैश्वर्यं प्रभुत्वकं त्वं भूर्जलं भवास्तेजो नीलस्त्वं त्वं तथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं चैषणात्रयं त्वं परीक्षा तितिक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाड्यं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेवः अहं त्वं वीतिहोत्रस्त्वं त्वं गुरुः ऋषभस्तथा तवैवांशकलावेश
विभूतिसृष्टिजं त्विदं यत्किञ्चिद्दृश्यते चापि भुज्यते लीयतेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिदं सदा दानमेवं न तु न्यासं नापि कुसेदकं तथा यथेष्टविनियोगार्हं समर्पयामि मां त्वहम् इति स्तुत्वा राधिके सम्पपात पादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थापयद् ऊर्ध्वकं समाश्रलिष्य पुनर्हस्तौ दत्त्वा तस्य च मूर्धनि न्ययुङ्क्तवरलाभार्थं वीतिहोत्रं हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षं गमिष्यस्य अक्षरं धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महत्तीर्थं ऋषभाख्यं सरोवरे वीतिहोत्राभिदं तीर्थं सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धं मोक्षदं शुभं हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासं वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिं योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च राधिके तत्र संस्नाना नाशमेष्यन्ति पातकम् आर्द्रं शुष्कं महस्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज् जलपानादपि द्रुतं तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलं ऋषभस्यालयकर्तुर्मम धामाक्षरं भवेत् इत्येवं भगवानाह राधिके तीर्थवैभवं पठनाश्रवणाच्चास्य भवेत् तत्तीर्थजं फलम् श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुम्वापिका क्षेत्रे जातं योगेश्वरं प्रति वीतिहोत्रो महो योगे वने योगेश्वरो भवत् हिमाचले बदर्यां स तपस्तेपेति दारुणं सर्वयोगकलः प्राप यथा शम्भुस्तथा भवत् तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत् ऊर्जा कृष्णाष्टमी जन्म महोत्सवश्च यः कृतः शारदा पूजनाद्यं च यन्नकोटमहोत्सवः एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ आययौ कुम्कुमवापे क्षेत्रे कृष्णनारायणं सहस्ररूपधर्तासौ वीतिहोत्रः समाधिमान् मार्गशीर्षतृतीयायाम् अश्वपट्टसरस्तटे सेतुमाश्रित्य च न्यग्रोधा अस्याधोधान्निजासनं सहस्ररूपधर्तासौ संकल्प्य निशसादः मम मूलस्वरूपं च अगत्याश्लिष्येत्रमापतिः ततः सहस्ररूपैश्च अश्लिष्येन्मां स प्रभुः पुनः ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे निवस्येत्र सदानुगः मोक्षं प्रसादयिष्येत्र बदर्यान प्रयोजनं न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः यत्रात्मनो भवेत् पुष्टिर्येन तरति सागरम् यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेज्जनः यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेज्जनः यस्माच्छिक्षामवाप्येत
ऐश्वर्यं च मत्कृतिं तथा दिव्यभावमधितिष्ठेत्तं गुरुं त्वाश्रयेज्जनः। गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः। लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा। अलौकिकेन शिष्येण अलौकिका गुरवो धृताः। मयाप्यलौकिकः सोऽयं कर्तव्यो भगवान् गुरुः। यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते। माता गुरुर्हि जनुदा पिता गुरुर्हि बीजदः। अन्ये रक्षाकराः सन्ति देहस्य गुरवो हि ते। भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः। तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि। कलाकौशल्यशिक्षाया दातारो गुरवोऽपि च। त एते देहयात्राया भवन्ति गुरवः खलु। आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः। धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः। ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः। वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः। निर्मूलां वासनां कृत्वा परमेशप्रदर्शकः। आत्मना परमात्मानं प्रापको दिव्यमोक्षदः। ब्रह्मलोकप्रेषकश्च गुरुः श्रेष्ठतमो हि सः। गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम्। अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः। गमयत्यक्षरं धाम रमयत्यपि धामिना। गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः। गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान्। साधुशीलो गुरुश्चापि नारायणः परो गुरुः। भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः। गुरोः साक्षात्कारयिता गुरुर्गुरुर्यतोऽत्र सः। स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः। गुरुः सर्वावताराणां सतीनां च सतां गुरुः। ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां। पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्युवासिनां प्रजेशानां कर्मठानां भक्तानां च परो गुरुः। गुरूणां यावतामग्र्यो नारायण गुरोर्गुरुः। अनादि श्रीकृष्ण नारायणः श्रीकृष्णवल्लभः। श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः। श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां। मया लब्धः समे पूर्णं करिष्यत्येव मानसं। निवस्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरम्। संचिन्तेति वीतिहोत्र ध्यानमग्नः सहस्रधा। सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे। स्नातारो गुहपरश्चर्यं कस्येमानि समानि वै। रूपाणि के चागता वै योगिनोऽत्र सहस्रशः। समवेशाः समदेहा समाङ्गाः सन्ति सदृशाः। समकेशाः समध्यानाः समानपरिमाणकाः। भ्रातरो वा भवन्त्येते धाम मुक्ता भवन्ति वा। बदरीवासिनो वापि श्वेतमुक्ताः किमागताः। शङ्करस्य गणाः किं वा देवास्तापसरूपिणः। साध्या वा देवता यद्वा मेरुवासा हि तापसाः। क एते तु भवेयुर्वै चन्द्रास्या भास्करप्रभाः। ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः। न वदन्ति न पश्यन्ति न प्राणान् चालयन्त्यपि। स्थिरमानाः स्थिरचिता ईश्वरः स्युश्च केन्विमे। इत्येवं तर्कयन्तो वै कुम्कुं वापिका जनाः। सङ्घशो वै समायान्ते द्रष्टुं कुतूहलान्विताः। केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च। प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते। अस्य दर्शनलाभार्थं
नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे अधुना ते दृश्यतां गताः रुद्राः सहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो द्रष्टुमायान्ति सद्वरम् तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ते दिक्पालाः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्राः सहस्रशः वैमानिकाः समायान्ते लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ते यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुर्गान्धर्वा यक्षा वा धनदाश्च वा चारणाः पर्वतवासा मुनयो वा वनस्थिताः परं सादृश्यमेवैषा मपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतं ये वा के वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्दैवयोगेन पुण्यवद्भिः सुभाग्यकैः अवश्यमेषां विज्ञानं क्षणेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः सङ्घश एवः प्रपश्यन्ति सरस्तीरे सहस्रयोगिनस्तदा अथ श्रीमद्बालकृष्णो नारायण गुरुर्गुरो समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दं जानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समुत्तोल्य समाहूय नाम्ना तं वीतिहोत्रका उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनं समाश्लिष्यद्धसस्तूर्णं स्वयं सहस्रधाभवत् समुत्थितैः सहस्रस्व रूपैराश्लिष्यदच्युतः ततस्तूर्णं हरिश्चैका स्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावत् श्रीबालकृष्णोऽपि बभूव ऋषभो गुरुः वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठापरः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषो वीतिहोत्रोऽपि च गुरु मृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरं त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्ण नारायणस्त्वं परमेश्वरः अवताराः ऋषभाद्यास्तवैव श्रीपते विभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणं सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणं भूमा त्वं पुरुषः संज्ञः पुरुषोत्तम इत्यपि ब्रह्मविष्णुमहेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान् महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनु कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां
वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानाम् अन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चास्ये त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रियस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मन्मथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ज्ञेयमेव त्वमेवासि परेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं शक्तिर्बलं त्वमेव च नीतिर्भक्तिवृषो रागो वैराग्यं च त्वमेवः त्वं प्राणस्त्वं जीवनं च नैकधा चैकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमैश्वर्यं प्रभुत्वकं त्वं भूर्जलं भवास्तेजो नीलस्त्वं त्वं तथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं चैषणात्रयं त्वं परीक्षा तितिक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाड्यं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेवः अहं त्वं वीतिहोत्रस्त्वं त्वं गुरुर्षभस्तथा तवैवांशकलावेश विभूतिसृष्टिजं त्विदं यत्किञ्चिद्दृश्यते चापि भुज्यते लीयतेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिदं सदा दानमेवं न तु न्यासं नापि कुसेदकं तथा यथेष्टविनियोगार्हं समर्पयामि मां त्वहम् इति स्तुत्वा राधिके सम्पपात पादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थापयद् ऊर्ध्वकम् समाश्रलिष्य पुनरहस्तौ दत्त्वा तस्य च मूर्धनि न्ययुङ्क्तवरलाभार्थं वीतिहोत्रं हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षं गमिष्यस्य अक्षरं धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महत्तीर्थं ऋषभाख्यं सरोवरे वीतिहोत्राभिदं तीर्थं सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धं मोक्षदं शुभं हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासं वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिं योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च राधिके तत्र संस्नाना नाशमेष्यन्ति पातकम् आर्द्रं शुष्कं महस्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज् जलपानादपि द्रुतं तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलं ऋषभस्यालयकर्तुर्मम धामाक्षरं भवेत् इत्येवं भगवानाह राधिके तीर्थवैभवं पठनाच्छ्रवणाच्चास्य भवेत् तत्तीर्थजं फलम् श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुम्वापिका क्षेत्रे जातं योगेश्वरं प्रति वीतिहोत्रो महो योगी वने योगेश्वरो भवत् हिमाचले बदर्यां स तपस्तेपेति दारुणं
सर्वयोगकलः प्राप यथा शम्भुस्तथाभवत् तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत् ऊर्जा कृष्णाष्टमी जन्म महोत्सवश्च यः कृतः शारदा पूजनाद्यं च यन्नकोटमहोत्सवः एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ आययौ कुङ्कुमवापे क्षेत्रे कृष्णनारायणं सहस्ररूपधर्तासौ वीतिहोत्रः समाधिमान् मार्गशीर्षतृतीयायाम् अश्वपट्टसरस्तटे सेतुमाश्रित्य च न्यग्रोध अस्याधोधान्निजासनं सहस्ररूपधर्तासौ संकल्प्य निशसादः मम मूलस्वरूपं च अगत्याश्लिष्येत्रमापतिः ततः सहस्ररूपैश्च अश्लिष्येन्मां स प्रभुः पुनः ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे निवस्येत्र सदानुगः मोक्षं प्रसादयिष्येत्र बदर्यानप्रयोजनं न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः यत्रात्मनो भवेत् पुष्टिर्येन तरति सागरं यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेज्जनः यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेज्जनः यस्माच्छिक्षामवाप्येत ऐश्वर्यं च मत्कृतिं तथा दिव्यभावमधितिष्ठेत्तं गुरुं त्वाश्रयेज्जनः गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा अलौकिकेन शिष्येण अलौकिका गुरवो धृताः मयाप्यलौकिकः सोऽयं कर्तव्यो भगवान् गुरुः यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते माता गुरुर्हि जनुदा पिता गुरुर्हि बीजदः अन्ये रक्षाकराः सन्ति देहस्य गुरवो हि ते भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि कलाकौशल्यशिक्षाया दातारो गुरवोऽपि च त एते देहयात्राया भवन्ति गुरवः खलु आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः निर्मूलां वासनां कृत्वा परमेशप्रदर्शकः आत्मना परमात्मानं प्रापको दिव्यमोक्षदः ब्रह्मलोकप्रेषकश्च गुरुः श्रेष्ठतमो हि सः गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम् अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः गमयत्यक्षरं धाम रमयत्यपि धामिना गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान् साधुशीलो गुरुश्चापि नारायणः परो गुरुः भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः गुरोः साक्षात्कारयिता गुरुर्गुरुर्यतोऽत्र सः स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः गुरुः सर्वावताराणां सतीनां च सतां गुरुः ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्युवासिनां
प्रजेशानां कर्मठानां भक्तानां च परो गुरुः गुरूणां यावतामग्र्यो नारायण गुरुर्गुरुः अनादि श्रीकृष्ण नारायणः श्रीकृष्णवल्लभः श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां मया लब्धः समे पूर्णं करिष्यत्येव मानसं निवस्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरं संचिन्तेति वीतिहोत्रो ध्यानमग्नः सहस्रधा सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे स्नातारो गुहपरश्चर्यं कस्येमानि समानि वै रूपाणि के चागता वै योगिनोऽत्र सहस्रशः समवेशाः समदेहा समाङ्गाः सन्ति सदृशाः समकेशाः समध्यानाः समानपरिमाणकाः भ्रातरो वा भवन्त्येते धाम मुक्ता भवन्ति वा बदरीवासिनो वापि श्वेतमुक्ताः किमागताः शङ्करस्य गणाः किं वा देवास्तापसरूपिणः साध्या वा देवता यद्वा मेरुवासाहि तापसाः क एते तु भवेयुर्वै चन्द्रास्या भास्करप्रभाः ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः न वदन्ति न पश्यन्ति न प्राणाञ्चालयन्त्यपि स्थिरमानाः स्थिरचिता ईश्वरः स्युश्चकेन्विमे इत्येवं तर्कयन्तो वै कुम्कुं वापिका जनाः सङ्घशो वै समायान्ते द्रष्टुं कुतूहलान्विताः केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते अस्य दर्शनलाभार्थं नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे अधुना ते दृश्यतां गताः रुद्राः सहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो द्रष्टुमायान्ति सद्वरं तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ते दिक्पालाः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्राः सहस्रशः वैमानिकाः समायान्ते लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ते यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुर्गान्धर्वा यक्षा वा धनदाश्च वा चारणाः पर्वतवासा मुनयो वा वनस्थिताः परं सादृश्यमेवैषा मपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतं ये वा के वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्दैव योगेन पुण्यवद्भिः सुभाग्यकैः अवश्यमेषां विज्ञानं क्षणेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः सङ्घश एवः प्रपश्यन्ति सरस्तीरे सहस्रयोगिनस्तदा अथ श्रीमद्बालकृष्णो नारायण गुरुर्गुरु समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दं जानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समुत्तोल्य समाहूय नाम्ना तं वीतिहोत्रक उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनं समाश्लिष्यद्धसस्तूर्णं स्वयं सहस्रधाभवत् समुत्थितैः सहस्रस्व रूपैराश्लिष्यदच्युतः ततस्तूर्णं हरिश्चैक स्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावत् श्रीबालकृष्णोऽपि बभूव ऋषभो गुरुः
वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठा परः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषो वीतिहोत्रोऽपि च गुरु मृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरम् त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्ण नारायणस्त्वं परमेश्वरः अवतारा हर्षभाद्यास्तवैव श्रीपते विभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणं सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणं भूमा त्वं पुरुषः संज्ञः पुरुषोत्तम इत्यपि ब्रह्मविष्णुमहेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान् महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनु कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानाम् अन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चास्य त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रियस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मन्मथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ज्ञेयमेव त्वमेवासि परेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं शक्तिर्बलं त्वमेव च नीतिर्भक्तिवृषो रागो वैराग्यं च त्वमेवः त्वं प्राणस्त्वं जीवनं च नैकधा चैकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमैश्वर्यं प्रभुत्वकं त्वं भूर्जलं भवास्तेजो नीलस्त्वं त्वं तथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं चैषणात्रयं त्वं परीक्षा तितिक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाड्यं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेवः अहं त्वं वीतिहोत्रस्त्वं त्वं गुरुः ऋषभस्तथा तवैवांशकलावेश विभूतिसृष्टिजं त्विदं यत्किञ्चिद्दृश्यते चापि भुज्यते लीयतेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिदं सदा दानमेवं न तु न्यासं नापि कुसेदकं तथा यथेष्टविनियोगार्हं
समर्पयामि मां त्वहम् इति स्तुत्वा राधिके सम्पपात पादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थापयत् ऊर्ध्वकम् समाश्रलिष्य पुनर्हस्तौ दत्त्वा तस्य च मूर्धनि न्ययुङ्क्तवरलाभार्थम् वीतिहोत्रम् हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षम् गमिष्यस्य अक्षरम् धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महत्तीर्थम् ऋषभाख्यम् सरोवरे वीतिहोत्राभिदम् तीर्थम् सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धम् मोक्षदम् शुभम् हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासम् वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिम् योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च राधिके तत्र संस्नाना नाशमेष्यन्ति पातकम् आर्द्रं शुष्कं महस्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज् जलपानादपि द्रुतम् तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलम् ऋषभस्यालय कर्तुर्मम धामाक्षरं भवेत् इत्येवं भगवानाह राधिके तीर्थवैभवम् पठनाच्छ्रवणाच्चास्य भवेत् तत्तीर्थजं फलम् श्रीलक्ष्मीनारायण संहितायां श्रीलक्ष्मीनारायण सहस्रनाम स्तोत्रम् श्रीलक्ष्मीनारायणार्पणमस्तु। ओं श्रीलक्ष्मीनारायणाय नमः।